गं हरेः पुलकपूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरभाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुक्ता मुहुर्विदधतीवदने मुरारे प्रेमत्रपा प्रणीतानि गतागतानि मालातृशोर्मधुकरीव महोद्बलेया सा मे श्रियं दिशतु सागरसम्भवायाः आमीताक्षमधिकं यमुना मुकुन्दम् आनन्दगन्धमनिमेषमनङ्गतन्तम् आकेकरस्थितगणीनिकपश्मनेत्रौ भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः आत्मन्दरे मधुचितश्रुतकौस्तुभेया आरावलीवहरिनीलमयी विभाति कामप्रता भगवतोऽपि कटाक्षमाया कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितोरसिकैटभारे दारादरे स्फुरति यादडिदङ्गनेव मातुः समस्तजगदां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यबाजि मधुमादिनि मन्मथेन मय्यापदे तदिह मन्त्रमीक्षणार्थम् मन्दालसं च मकरालय कन्यकाया विश्वामरेन्द्रपदविप्रमदानदक्षम् आनन्दयेदुरधिकं मुरविद्विषोऽभि ईशन्निशीतदुमयीक्षणमीक्षणार्धम् इन्दीवरोदर सहोदरमिन्द्राय इष्टाभिशिष्टमदयोऽभि ययाद्ययाद्रविष्ट्या प्रविष्टपबदं सुलभं लभन्ते दृष्टिप्रहृष्टकमलोदरदीप्तिरिष्ट पुष्टिं कृशिष्ट मम पुष्करविष्टरायाः अद्यात्ययानुभवनो त्रिविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दद्यात्यनानुभवनो त्रिविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म कर्म मम टीयशिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाः कीर्देवदेति गरुडध्वज सुन्दरीति त्यागम्बरीति शशिशेखर वल्लभेति सृष्टिस्थिति प्रलय केलिषु संस्थिताया तस्यै नमस्त्रिभुवनैक गुरोस्तरुण्यै स्तुत्यै नमोऽस्तु शुभकर्म बलप्रसूद्यै तस्यै नमोऽस्तु रमणीय गुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळीकणिबाणनायै नमोऽस्तु दुःखोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै
नमोऽस्तु नारायण वल्लभायै नमोऽस्तु हेमाम्बुजपीडिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयाबरायै नमोऽस्तु शार्ङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि शरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यदानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षमुग्मासनाविधिः सेवकस्य ककलार्थसम्पतः सन्दनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलदमां शुकगन्धमाल्यशोभे भगवतीं हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् भगवतीं हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् हस्तिभिः कनककुम्भमुखावसृष्ट सर्वर्वाणि विमलचारु जलाप्सुदाङ्गीं पातर्नमामि जगतां जननीमशेषलोकातिनादगृहिणीं पुतांशिपुत्री कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम् असिञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिर्मूर्तिरन्वहम् मयीं त्रिभुवनमातरं भ्रमा गुणाधिक गुरुधर भाग्यभागिनः पवन्दिते भुवि बुधभाविराशया